संघृष्टबालातबोद्धमालाक्षारसारुण्यतारुण्य लक्ष्मी गृहीताङ्घ्रिपद्मे सुपद्मे उमे। सुरुचिर नवरत्नपीठस्थिते सुस्थिते रत्नसिंहासने रत्नपद्मासने शङ्खपद्मद्वयोपाश्रिते तत्र विघ्नेशदूर्वावतु क्षेत्रपालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्जुळा मेनकाद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः संश्रिते शक्तिभिः सेविते धातृलक्ष्म्यादिशक्त्यष्टकै संयुते मातृकामण्डलैर्मण्डिते।